वज्रे हदानवदन जय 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 कपीसो। यो शान्तिरन्तरिक्षं शान्ति पृथ्वी शान्तिराप शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्ति सर्वगुण शान्ति शान्तिरेव शान्ति सामा शान्तिरेधि हरिः ओं आयत्नेन यज्ञमयदन्तदेव सानि धर्माणि प्रथमान्य सन्नते अनाकं महिमानः सजन्त यत्र पूर्वे साध्याः सन्तिदेवाः श्रीमन्तिकावकुलचम्पकपाठलब्धे पुण्णागजादिकरवेरसालपुष्पै विश्वप्रभावतुलसीदलमञ्जलिभिः साम्भोजयामि जगदीश्वर मे प्रसीद। नानासुगन्धपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया